कल्पान्तर्कल्पकालान्तां कल्पद्रुसमकल्पितां कल्पद्रुसमकल्पितां कल्पपूर्वां कल्पमध्यां चित्प्रभां हृदि भावये कान्तवासिनीं वन्दे एकदन्तप्रसूं शिवां एकानेकैक्यरूपां च एकशक्तिस्वरूपिणीम् ईशावामार्धभागेशीं जगदीश्वरीं ईक्षामात्रेष्टदां नौमि मोक्षमार्गप्रदायिनीं लक्ष्मी सरस्वतीरूपां लास्यलीलाविनो विलोहितां ललितां लालितां लोकैः अक्षसूर्यसमप्रभां ह्रीङ्कारोष्टां च तत्रस्थां ह्रीङ्कारां तत्स्वरूपिणीं हिरण्यवर्णां सौवर्णरेखारूपां नमाम्यहं हसत्कुसुमसङ्काशां हाकिन्यादिसमावृतां हरार्धभागसंश्लिष्टां स्मरामि जगदम्बिकां सरसीरुहसङ्काशां सरोजदललोचनां सरोवरसमीपस्थां सगुणां भावये हृदि करुणापूर्णनयनां कुरुविन्दप्रियां शिवां कलवाणीस्वरूपां तां करवामि नमस्कृतिं हरगात्रमहाशक्तिं हरितारण्यवासिनीं हरितालङ्कृतां देवीं करोमि करसम्पुटं कलकारपृथिवी भूतां लताकुञ्जनिवासिनीं ललिताकारां मिलिताधरमाश्रये ह्रीरूपानन्दमाकन्दां हीरलहारां हिरण्मयीं ह्रीङ्कारत्रय मध्यस्थां हिमवत्सदृशां भजे सकलानन्दां सकृत्प्रीतिप्रदायिनीं समाहारां सदाप्यैकां सदा मनसि भावये कल्याणसम्पन्नां कल्लोलाङ्गीं कलाधरां कलनादप्रियां देवीं कलये नाशिनीं लताङ्गीं लाकिनी सेव्यां ललितालङ्कृततालकां ललिताकारसम्पुष्टां लसद्वेणीं भजे सदा ह्रीमित्यालापसम्भृष्टां ह्रीं लक्ष्मीं ह्रीं सरस्वतीं ह्रीं शिवां च त्रिभावस्थां ह्रीङ्कारीं च नतोऽस्मि तां श्रीविद्याषोडशाकारां श्रीनिकेतरसायनीं श्रीलसद्वदनां शुभ्रां श्रूयेतां श्रीस्वरूपिणीं श्रीविद्यामन्त्रमालेयं प्रातः स्नात्वा स्थिरं जपेत् श्रीदेवी स्वयमागत्य श्रीविभूतिं प्रदास्यति सन्मङ्गलानि भवन्तु।